श्रीहरे नम नमन गोवंद गोविंद श्रीकृष्णस्त ओं नमो भगवे वासुदेवाय श्रीकृष्णा पर्रह्मणे नम गुवायुरप्प्परण नारायण दसक लवन शनक प्रवेश क्रमेण सर्गे परवर्तमे कदा दिव्या सनकादस्ते विकुंडलोकम रे मारुदमन्दिरे स मनोज्ञैः श्रेयशनगा शनकाननाद्यै ननेकवापि मुनिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरदीतकक्ष्याः भवद्दे दृक्षून् भवनं विविक्षु द्वास्तौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापगोपः सर्वं भवत्प्रेरणयैव वा भूमन् वैकुण्ठलोकानुचिदप्रचेष्टौ कुष्टौ युवां दैत्यगतिं भजेतम् यदि प्रसब्दौ भवदाश्रयौ तौ हरिस्मृतिनेमदुस्तान् तदेत धान्याय दा भवानभक्तः सहैव लक्ष्म्यां बहिरम्बुजाक्ष गगेश्वरां सार्पितचारु बाहो राणरानन्तयं स्ता न विराममुद्या प्रसाद्य गीर्भिस्तुवधो मुनीन्द्रा ननन्यना वद पार्श्वौतौ संरभयोगेन भवेस्त्रिभिर्मा मुभेधमिध्याधकृपाण्यकाव्य त्वदीय मृद्ध्या वद काश्यपात्तौ सुरारिवीरा उदिधौ त्यास उद्भादन कष्टश्रेष्ठौ यमौच लोगस्य यमाविवान्यौ हिरण्यपूर्व कसेपो किलेक परो हिरञ्जाक्ष इति प्रतीतः उभौ प्रभा उभौ बवान् नादमशेषलोकं रुसान्यरन्दा निजवासनां धौ तयो हिरण्याक्ष महासुरेंद्रौ रणाय धावन्न नवाप्त वैरी बवत्प्रिया मुष्मा शलीले निमञ्जय दिमञ्जय ससार सा द्वार विनदन तथावान तदो जले ईशं सकृशं भवन्तं मे सम्यप भक्तैकदृश्य स कृपानि ते त्वं निरुन्धिरोगात्मरुधालये स सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्दा श्रीहरये नमः रमारमन गोविन्द गोविन्द श्रीकृष्णार्पणमस्तु ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः